ನಮಸ್ಕಾರ ಭಕ್ತರೇ ರೋಹಿಣಿ ನಕ್ಷತ್ರದ ಕಾಲಾಷ್ಟಮಿಯ ಈ ದಿನ ನಾವು ಶ್ರೀ ಭೈರವ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ದೊಡ್ಡ ದೊಡ್ಡ ದೋಷಗಳು ಕೂಡ ಪರಿಹಾರವಾಗುತ್ತವೆ ಸುಖ ಶಾಂತಿ ಲಭಿಸುತ್ತದೆ ಸಂಕಷ್ಟಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಮತ್ತು ಭಯವು ದೂರವಾಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ನರಕದ ಮಾರ್ಗಗಳು ಯಾವುದು ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಹೇಳಲಾಗಿದೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ त्रिविधं नरकस्येदम् द्वारं नाशनमात्मनः कामः क्रोधस्तता लोभा तस्मादेतत्रयम् त्यजेत् ई श्लोकदर्ता हीगिदे ಆತ್ಮನಾಶವನ್ನು ಮಾಡುವ ನರಕದ ಮಾರ್ಗಗಳು ಕಾಮ ಕ್ರೋಧ ಲೋಭ ಹೀಗೆ ಮೂರು ಈ ಮೂರನ್ನು ತ್ಯಜಿಸಬೇಕು ಎಂದು ಭಕ್ತರೆ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲನ್ನು ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ಭೈರವ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೇ कण्णुमुच्चि मंत्रवन्नु पूर्ति नूर सर्ति केळी। ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रा भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रा ॐ भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रा ं भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भ्रा भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्राम् भैरवाय नमः ॐ भ्रां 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 भैरवाय नमः ॐ भैरवाय नमः ॐ शं भैरवाय नमः ॐ भैरवाय नमः ॐ भैरवाय नमः ॐ भैरवाय नमः ॐ श्रं भैरवाय नमः ॐ भैरवाय नमः ॐ श भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ श्रा भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ श्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रा भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्राम् भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ भ्रां भैरवाय नमः ॐ श्रा भैरवाय नमः